सर्वेभ्यो नमस्कारः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमा अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करम्। ॐ श्रीमात्रे नमः। श्रीशङ्करविरचितं मातृपञ्चकम्। मातृपञ्चकं श्रीशङ्कराचार्येण विरचितमस्ति। अस्मिन् पञ्च पद्यानि सन्ति। मातृपञ्चके आचार्यः मातुः महत्त्वं दर्शयति। शङ्कराचार्यस्य जन्म केरळेषु एर्णाकुळं जनपदे कालटी ग्रामे अभवत्। स्वदेशं त्यक्त्वा अष्टमे वयस्येव सन्न्यासार्थं गतवान्। मातुः आर्याम्बायाः अतीव दुःखम् आसीत् यत् सन्न्यासी भवति चेत् पुत्रः तस्याः मरणकाले अपि समीपे न भविष्यति इति। तत् ज्ञात्वा स्मरणमात्रेणेव मातुः समीपम् आगमिष्यामि इति शङ्करः वचनं दत्तवान्। ब्रह्मसत्यं जगन्मिथ्या जीवो ब्रह्मेव नापरः इति अद्वैतसिद्धान्तप्रचरणे स्वजीवनं समर्पितवान् आचार्यः। बहूनि भाष्याणि स्तोत्राणि प्रकरणग्रन्थान् च विलिख्य चतुरः मठान् स्थापयित्वा च सनातनधर्मस्य प्रतिष्ठापनम् अकरोत्। प्रस्थानत्रयस्य भाष्यम् अन्यतममस्ति। अन्त्यवेलायां माता शङ्करं द्रष्टुम् ऐच्छत्। शङ्करः स्ववचनानुसारं कालटीं प्रत्यागतवान्। महातपस्विनः तस्य सान्निध्ये एव माता दिवङ्गता। शङ्करः यथाविधि मातुः अन्त्यसंस्कारम् अकरोत्। तस्मिन् अवसरे मातृवन्दनरूपेण श्लोकपञ्चकम् आचार्येण रचितम्। इदमेव मातृपञ्चकम् इति ख्यायते। इदानीं श्लोकानां सामान्य अर्थं जानीमः। प्रथमः श्लोकः। आस्तां तावदीयं प्रसूतिसमये दुर्वारशूलव्यथा नैरुच्यं तनुशोषणं मलमयी शय्या च संवत्सरी एकस्यापि न गर्भभारभरणक्लेशस्य यस्याः क्षमो दातुं निष्कृतिमुन्नतोऽपि तनयस्तस्यै जनन्यै नमः। पदच्छेदः। आस्तां तावत् इयं प्रसूतिसमये दुर्वारशूलव्यथा नैरुच्यं तनुशोषणं मलमयी शय्या च संवत्सरी एकस्य अपि न गर्भभारभरणक्लेशस्य यस्याः क्षमः दातुं निष्कृतिम् उन्नतः अपि तनयः तस्यै जनन्यै नमः। अन्वयः। प्रसूतिसमये दुर्वारशूलव्यथा इयम् आस्तां तावत् नैरुच्यं तनुशोषणं संवत्सरी मलमयी शय्या च आस्तां तावत् यस्याः एकस्य गर्भभारभरणक्लेशस्य अपि निष्कृतिं दातुम् उन्नतः अपि तनयः न क्षमः तस्यै जनन्यै नमः। प्रसूतिसमये प्रसवसमये दुर्वारशूलव्यथा इयम् आस्तां तावत्। दुर्वारा शूलव्यथा दुःखेन वार्यते इति। दुर्वारा दुःखेन वारणीया वारयितुम् अशक्या असह्या शूलव्यथा। शूलम् अस्त्रविशेषः अतीव तीक्ष्णः भवति तस्य अग्रभागः। त्रिशूलम् इति प्रसिद्धम्। शूलव्यथा पीडा बाधा दुःखम्। शूलवेदनेन या पीडा भवति तथा अत्र तीव्रवेदना इत्यर्थः। प्रसूतिसमये या दुर्वारशूलव्यथा
असहनीयपीडा अतितीक्ष्णव्यथा इयम् आस्तां तावत् प्रसवसमये या शूलव्यथा इयं तिष्ठतु तावत् भवतु तावत् प्रसवपीडाविषये सर्वाः अपि मातरः होरहोरात्मकं भाषणं कर्तुं शक्नुयुः। आचार्यः अत्र वदति आस्तां तावत् सा व्यथा आस्तां तावत् मातुः अग्रिमं क्लेशं पश्यामः नैरुच्यं निर्गता रुचिः यस्मात् तस्य भावः नैरुच्यं नीरसत्वं विरसता गर्भावस्थायां किमपि खादितुं जिह्वायां रुचिः न भवति ये गृहम् आगच्छन्ति ते बहून् खाद्यपदार्थान् आनयन्ति किं प्रयोजनं किमपि खादितुं न शक्नोति गर्भिणी नैरुच्यं पुनः तनुशोषणं तनोः शोषणं शरीरकृशता सम्यक् न खादति चेत् शरीरं कृशं भवत्येव एवं बहु कष्टम् अनुभूय अन्ते प्रसूतिः अभवत् पश्चात् स्वस्था भवति वा वयं विनोदार्थं वदामः आरम्भे किञ्चित् क्लेशः भवति पश्चात् तत् शीलं भवति तत्तु सत्यमेव अग्रे प्रसवानन्तरं शिशुना सह संवत्सरी मलमयी शय्या च संवत्सरी संवत्सरस्य इयं संवत्सरसम्बन्धिनी मलमयी शय्या च मलमूत्र विसर्जेन दूषिता शय्या इयमपि आस्तां तावत् मलमयी शय्या च आस्तां तावत् यस्याः मातुः एकस्य गर्भभारभरणक्लेशस्य अपि गर्भस्य भारः गर्भभारस्य भरणं धारणं तस्य क्लेशः तस्य एकस्य क्लेशस्य अपि एकस्य कष्टस्य अपि निष्कृतिं दातुं निष्कृतिः निर्मुक्तिः प्रायश्चित्तं वा ऋणशोधनं वा प्रत्युपकारं कर्तुम् उन्नतः अपि तनयः पुत्रः न क्षमः न समर्थः अतः तस्यै जनन्यै नमः अहं साष्टाङ्गं नमस्करोमि इति तदेव वरम् प्रसवकाले माता यत् यत् कष्टम् अनुभूतवती तत्सर्वं को वा वर्णयितुं शक्नोति गर्भावस्थायां खाद्यपदार्थेषु रुचिः न भवति खादति चेदपि उद्वमति एवं कृशा भवति प्रसवानन्तरं का स्थितिः शिशोः परिचरणं न सुलभं कार्यं न्यूनात् न्यूनम् एकवर्षात्मकं मलमूत्रादिभिः मलीमसशय्यायां शयनं निद्रा विरहितासु रात्रिषु शिशोः परिचरणम् इदानीन्तनकाले शय्या मलमयी न भवति मातुः तावान् क्लेशः नास्ति शिशोः एव प्रभातपर्यन्तं डैपर् भारभरणक्लेशः एवं प्रकारेण कष्टं सहमानायाः मातुः कृते किं प्रत्यर्पयितुं शक्नोमि पुत्रः महान् भवतु तथापि एतादृशस्य त्यागस्य तुलनया किमपि कर्तुं सः न पारयति अतः अहं त्वां मातरं वन्दे तस्यै जनन्यै नमः तस्य अर्थः मातुः कृते अन्यत् किमपि न अपेक्षितं नमस्कारः एव पर्याप्तः इति न मातुः सन्तोषार्थं बहूनि कार्याणि पुत्रः करोति चेदपि तया अनुभूतस्य क्लेशस्य समानतया तत्सर्वं न भवति इति बोधयितुम् एवम् उच्यते तस्यै जनन्यै नमः प्रसूतिसमये दुर्वारशूलव्यथा इयम् आस्तां तावत् नैरुच्यं तनुशोषणं संवत्सरी मलमयी शय्या च आस्तां तावत्
यस्याः एकस्य गर्भभारभरणक्लेशस्य अपि निष्कृतिं दातुम् उन्नतः अपि तनयः न क्षमः तस्यै जनन्यै नमः। अत्र वृत्तं शार्दूल विक्रीडित। पुनः श्लोकं पठामः। आस्तां तावदीयं प्रसूतिसमये दुर्वारशूलव्यथा नैरुच्यं तनुशोषणं मलमयी शय्या च संवत्सरी एकस्यापि न गर्भभारभरणक्लेशस्य यस्याः क्षमो दातुं निष्कृतिमुन्नतोऽपि तनयस्तस्यै जनन्यै नमः। द्वितीयः श्लोकः। गुरुकुलमुपसृत्य स्वप्नकाले तु दृष्ट्वा यतिसमुचितवेषं प्रारुदो मां त्वमुच्चैः गुरुकुलमथः सर्वं प्रारुदत्ते समक्षं सपदि चरणयोस्ते मातरस्तु प्रणामः। गुरुकुलम् उपसृत्य स्वप्नकाले तु दृष्ट्वा यतिसमुचितवेषं प्रारुदः मां त्वम् उच्चैः गुरुकुलम् अथ सर्वं प्रारुदत् ते समक्षं सपदि चरणयोः ते मातः अस्तु प्रणामः। अन्वयः। हे मातः, त्वं स्वप्नकाले मां यतिसमुचितवेषं दृष्ट्वा तु गुरुकुलम् उपसृत्य उच्चैः प्रारुदः। अथ सर्वं गुरुकुलं सपदि ते समक्षं प्रारुदत्। हे मातः, ते चरणयोः प्रणामः अस्तु। शङ्करः बाल्यकालवृत्तान्तं कञ्चित् स्मरति। आचार्यः गुरुकुले पठन्नासीत्। तदा एकस्मिन् दिने हे मातः, त्वं स्वप्नकाले निद्रासमये स्वप्नदर्शने यतिसमुचितवेषं मां दृष्ट्वा तु यतेः समुचितः वेषः यस्य तं तादृशं मां सन्न्यासवेषे मां दृष्ट्वा काषायवस्त्रधारिणं मां स्वप्नकाले दृष्ट्वा तु स्वपुत्रं शङ्करं भिक्षुरूपेण स्वप्ने सा दृष्टवती। सः तु गुरुकुले आसीत्। अतः तं द्रष्टुं शीघ्रमेव गुरुकुलम् उपसृत्य पाठशालाम् उपागम्य उच्चैः प्रारुदः। उच्चैः भृशं त्वं रुदितवती। प्रा उपसर्गपूर्वकात् रुदिर् अश्रुविमोचने इत्यस्मात् लुङ्लकारे मध्यमपुरुष एकवचनं रूपम्। अथ सर्वं गुरुकुलं गुरुकुलस्य अन्तेवासिनः सर्वे सपदि ते समक्षं प्रारुदत्। सर्वे तत्क्षणं तव पुरतः अरुदन्। मातुः व्यसनं दृष्ट्वा सर्वेषां दुःखमभवत्। सपदि सर्वे तव पुरतः रोदनं कृतवन्तः। सपदि इति अव्ययम्। समक्षम् अक्ष्णोः समीपं प्रारुदत् लुङ्लकार प्रथमपुरुष एकवचनं रूपम्। हे मातः, ते चरणयोः प्रणामः अस्तु। तव पादकमलयोः मम नतिरस्तु। मम गुरुकुलाध्ययनकाले एकदा माता अहं सन्न्यासी अभवम् इति स्वप्नं दृष्ट्वा अश्रुपातं कृत्वा धावन्ती प्रातः एव आगतवती। तद्दृश्यम् अद्यापि मम स्मृतिपथे अस्ति। किं त्वं मां त्यजसि इत्युक्त्वा रुदतीं त्वां दृष्ट्वा मम गुरुः सहपाठिनः सर्वे रुदितवन्तः। तं प्रसङ्गं स्मृत्वा तस्याः प्रीतेः किं प्रत्यर्पणं कुर्यात् इति अजानन् नमस्करोति। मातः, त्वं स्वप्नकाले मां यतिसमुचितवेषं दृष्ट्वा तु गुरुकुलम् उपसृत्य उच्चैः
प्रारुदः। अथ सर्वं गुरुकुलं सपदि ते समक्षं प्रारुदत्। हे मातः, ते चरणयोः प्रणामः अस्तु। श्लोकं पठामः। अत्र वृत्तं मालिनी। गुरुकुलमुपसृत्य स्वप्नकाले तु दृष्ट्वा यतिसमुचितवेषं प्रारुदो मां त्वमुच्चैः गुरुकुलमथः सर्वं प्रारुदत्ते समक्षं सपदि चरणयोस्ते मातरस्तु प्रणामः। तृतीयः श्लोकः। न दत्तं मातस्ते मरणसमये तोयमपि वा स्वधावा नो देया मरणदिवसे श्राद्धविधिना न जप्तो मातस्ते मरणसमये तारकमनुरकाले सम्प्राप्ते मयि कुरु दयां मातरतुलाम्। पदच्छेदः। न दत्तं मातः ते मरणसमये तोयम् अपि वा स्वधा वा नो देया मरणदिवसे श्राद्धविधिना न जप्तः मातः ते मरणसमये तारकमनुः अकाले सम्प्राप्ते मयि कुरु दयां मातः अतुलाम्। अन्वयः। हे मातः, ते मरणसमये तोयम् अपि वा न दत्तं। मरणदिवसे श्राद्धविधिना स्वधा वा नो देया। मातः, ते मरणसमये तारकमनुः न जप्तः। मातः, अकाले सम्प्राप्ते मयि अतुलां दयां कुरु। हे मातः, ते मरणसमये तोयम् अपि वा न दत्तं। तोयं जलम्। तव मरणावस्थायां मया जलमपि न दत्तं। मरणसमये जलं दातुं न शक्तवान्। श्राद्धदिने का स्थितिः? मरणदिवसे, श्राद्धदिने, प्रतिवर्षं तस्यां तिथौ श्राद्धविधिना, श्राद्धानुष्ठानेन स्वधा वा नो देया, पितॄनुद्दिश्य हविस्त्यागः स्वधा, पितृभ्यः स्वधा इति वयं चतुर्थी विभक्तेः पठनावसरे श्रुतवन्तः खलु। मया सन्यासिना स्वधा न दातव्या। सन्यासिनां कृते निषिद्धं तदनुष्ठानम्। देया इत्यस्य स्थाने दत्ता इत्यपि पाठोऽस्ति। अग्रे। हे मातः, ते मरणसमये तारकमनुः न जप्तः। तव मरणवेलायां तारकमनुः, मनुः मन्त्रः, राममन्त्रं न जप्तवान्। प्राणगमनावसरे राममन्त्राः न उच्चरिताः। तारयति इति तारकं। संसारसागरात् तारयति तारकमन्त्रः। रामनामजपः सद्गतिप्रदः। रामनाममाहात्म्यं श्रुतम् अस्माभिः। सहस्रनाम तत्तुल्यं रामनामवरानने। ईश्वर उवाच, रामनाम सहस्रनाम तत्तुल्यमस्ति इति। एवं तारकमनुरपि न जप्तः। हे मातः, अकाले सम्प्राप्ते मयि अतुलां दयां कुरु। असमये आगते मयि, हे मातः, निस्तुलां कृपां प्रदर्शय। विलम्बेन आगतवन्तं मां क्षमस्व। अतुला नास्ति तुला, अतुला। मरणसमये आगन्तुं न शक्तवान्। गङ्गाजलं वा तीर्थजलं वा किमपि तव मुखे दातुं न शक्तवान्। राममन्त्रं तव कर्णे श्रावयितुम् अपि न शक्तवान्। सन्न्यासी इत्यस्मात् श्राद्धादीनि कर्माणि अपि कर्तुं न शक्नोमि। मातुः कृते किमपि कर्तुम् अहं न शक्तवान्। क्षमां याचेऽहम्। हे वात्सल्यनिधे, मयि अतुल्यां दयां कुरु मातः इति शङ्करः वदति। वस्तुतः आचार्यः समये आगतवान्। यथाविधि सर्वं कृतवान्। मात्रे भगवन्तम् अपि
दर्शितवान् इति ग्रन्थेषु प्रतिपादनमस्ति। तर्हि अत्र एवं किमर्थं दत्तम्? आचार्याणां स्तोत्राणि अस्मत्सदृशजनानां कृते अस्माकं बोधनार्थम् अस्ति इति अवगन्तव्यम्। यस्य कस्यापि एवंविधं दुःखं मनसि वर्तते, अहं मातुः कृते किमपि कर्तुं न शक्तवान् इति व्यसनमस्ति चेत् प्रायश्चित्तरूपेण इमं श्लोकं पठित्वा मनसा मातृवन्दनं कर्तुं शक्यते। हे मातः, ते मरणसमये तोयमपि वा न दत्तं, मरणदिवसे श्राद्धविधिना स्वधा वा नो देया। मातः, ते मरणसमये तारकमनुः न जप्तः। मातः, अकाले सम्प्राप्ते मयि अतुलां दयां कुरु। वृत्तं शिखरिणी। न दत्तं मातस्ते मरणसमये तोयमपि वा स्वधा वा नो देया, मरणदिवसे श्राद्धविधिना न जप्तो मातस्ते मरणसमये तारकमनुरकाले सम्प्राप्ते मयि कुरु दयां मातरतुलाम्। अग्रिमः श्लोकः। मुक्तामणिस्त्वं नयनं ममेति राजेति जीवेति चिरं सुतत्वम् इत्युक्तवत्यास्तव वाचि मातर्ददाम्यहं तण्डुलमेव शुष्कम्। मुक्तामणिः त्वं नयनं मम इति राजा इति जीव इति चिरं सुत त्वम् इति उक्तवत्याः तव वाचि मातः ददामि अहं तण्डुलम् एव शुष्कम्। अन्वयः। हे मातः, त्वं मम मुक्ता इति, मणिः इति, नयनम् इति, राजा इति। हे सुत, त्वं चिरं जीव इति उक्तवत्याः तव वाचि अहं शुष्कं तण्डुलम् एव ददामि। हे मातः, माम् उद्दिश्य मातुः वचनमस्ति। त्वं मम मुक्तामणिः इति, त्वं मम मुक्ता इति अथवा त्वं मम मणिः इति पृथक्त्वेन वा भवान् मम मुक्ता, मम मौक्तिकमस्ति, मम मणिः, मम रत्नम् इति, मम नयनं, नेत्रं, चक्षुस्तारा इति, राजा, मम राजकुमारः इति। राजा इत्यस्य चन्द्रः इत्यपि अर्थोऽस्ति। तथा चेत् इन्दुवदनः, सुन्दरः इत्यर्थे। यथा मलयाळे प्रसिद्धे शिशु स्वापगीते शिशुम् उद्दिश्य वदति, ओमन तिङ्गल् किडावो इति। ओमन सुन्दर तिङ्गल् इत्यस्य चन्द्रः इत्यर्थः। एवम् अत्र राजा इत्यस्य चन्द्रः इत्यर्थः अपि उचितः। त्वं मम मुक्ताननु, मणिः ननु, नयनं ननु, त्वं मम राजा ननु। पुनः माता वदति, हे सुत, त्वं चिरं जीव इति, आयुष्मान् भव इति, दीर्घायुरस्तु इति। इत्येवम् उक्तवत्याः, कथितवत्याः, लालनं कृतवत्याः तव वाचि, तव मुखे अहं शुष्कं तण्डुलमेव ददामि। इदानीम् अन्तिमवेलायां मरणानन्तरम् आचारपूर्वकं शुष्कं तण्डुलं समर्पयितुमेव शक्नोमि। मम माता बाल्ये मां बहु लालयति स्म। कथं? ननु त्वं मम मौक्तिकं, मम रत्नं ननु, मम कृष्णतारका ननु, मम राजा ननु इत्येवम् अहम् आहूतः। त्वं चिरं जीव इति आशिषा अनुगृहीतवती। वात्सल्यमूर्तेः तव मुखे शुष्कं तण्डुलं स्थापयितुमेव समर्थोऽस्मि अधुना इति आचार्यः कथयति। मातः, त्वं मम मुक्ता इति, मणिः इति, नयनम् इति, राजा इति, सुत, त्वं चिरं जीव इति उक्तवत्याः तव वाचि अहं शुष्कं तण्डुलमेव ददामि। वृत्तम् उपजातिः।
मुक्तामणिस्त्वं नयनं ममेति राजैति जीवेति चिरं सुतत्वम् इत्युक्तवत्यास्तव वाचि मातर् ददाम्यहं तण्डुलमेव शुष्कम्। पञ्चमः श्लोकः। अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः कृष्णेति गोविन्द हरे मुकुन्देत्यहो जनन्ये रचितोऽञ्जलिस्ते। अम्ब इति तात इति शिव इति तस्मिन् प्रसूतिकाले यत् अवोचः उच्चैः कृष्ण इति गोविन्द हरे मुकुन्द इति अहो जनन्ये रचितः अञ्जलिः ते। अन्वयः। तस्मिन् प्रसूतिकाले अम्ब इति तात इति शिव इति कृष्ण इति गोविन्द हरे मुकुन्द इति उच्चैः अवोचः अहो जनन्ये ते अञ्जलिः रचितः। तस्मिन् प्रसूतिकाले तव प्रसवसमये त्वं पीडया उच्चैः आहूतवती। कथं? हे अम्ब इति, हे मातः, हे तात, हे पितः, शिव इति, कृष्ण, गोविन्द, हरे, मुकुन्द इति उच्चैः अवोचः। ब्रूञ् व्यक्तायां वाचि इत्यस्मात् लुङ् लकारे मध्यमपुरुष एकवचनम्। अतिशयेन अवदः त्वं प्रालपः रुदितवती। पीडा समयेऽपि उत्तमानि पदानि भगवन्नामानि वक्तव्यानि इति पाठः अस्माकं कृते। असमीचीनानि पदानि कदापि न प्रयोक्तव्यानि। अग्रे अहो जनन्ये तुभ्यं ते भवत्यै अञ्जलिः रचितः। मया अञ्जलिः रचितः। प्राञ्जलिं रचयाम्यहं प्रणतोऽस्मि। अत्र रचितोऽयमञ्जलिः इत्यपि पाठोऽस्ति। हे मातः प्रसवपीडाम् असहमाना त्वम् अम्ब तात शिव कृष्ण हरे गोविन्द मुकुन्द इति अवदः। एवं भगवतः नामानि उक्त्वा माता दुःखम् असहत इति मया श्रुतम्। मातः अहं त्वां प्राञ्जलिः अभिवादयामि, नमस्करोमि इति। तस्मिन् प्रसूतिकाले अम्ब इति तात इति शिव इति कृष्ण इति गोविन्द हरे मुकुन्द इति उच्चैः अवोचः अहो जनन्ये ते अञ्जलिः रचितः। वृत्तम् उपजातिः। अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः कृष्णेति गोविन्द हरे मुकुन्देत्यहो जनन्ये रचितोऽञ्जलिस्ते। एवम् आचार्यः प्रार्थनापुरस्सरं मातरं नमस्कृत्य मातृपञ्चकम् उपसंहरति इति श्रीमच्छङ्कराचार्य विरचितं मातृपञ्चकम्। देवीदेव स्तुत्यर्थम् अनेकानि स्तोत्राणि सन्ति, परन्तु मातृवन्दनस्तोत्राणि विरलानि सन्ति। अतः इदं मातृपञ्चकम् अमूल्यमस्ति। अस्तु, समापयामः। शङ्करं नमामि। वन्दे मातरम्। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्ति। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः।